श्री गुरुभ्यो नमः श्रीमते एकमांत महादेशिकाय नमः श्रीमान् वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि भारतीयानाम् अस्माकमिदं सौभाग्यं वर्तते यत् अस्मत् पूर्वजाः पारलौकिक विषय जिज्ञासव तपोध्यानादि प्रक्रियादिभिः त्रिकालज्ञानिनस्सन्तः मानवानां समेषां जीवनमार्गदर्शनाय नैकान् साम्प्रदायान् प्रावर्तितवन्तः तेषु द्वैताद्वैतविशिष्टाद्वैताः मुख्यः अद्वैतमार्गस्य प्रवर्तकाः श्री शङ्कराचार्याः द्वैतसिद्धान्तस्य प्रवर्तकाः मध्वाचार्याः विशिष्टाद्वैतसिद्धान्तस्य श्रीरामानुजाचार्याः इत्येते त्रयः आचार्याः अपि दाक्षिणत्याः इत्यन्यः कश्चन विशेषः पुनः प्रत्येकं सम्प्रदाये विविधेषु कालेषु नैकाः आचार्याः समुत्पन्नाः ये तेषां तेषां पूर्वाचार्याणां सद्गुरूणां मार्गमवलम्ब्य सम्प्रदायम् अनुवर्तितवन्तः तस्मिन् क्रमे विशिष्टाद्वैतसम्प्रदायस्य प्रवर्तकाः श्रीरामानुजाचार्याः तेषां मार्गे वेदवेदाङ्गपारङ्गताः विविधशास्त्रेषु कुशलाश्च नैके आचार्याः विविधेषु कालेषु सम्बभूः तेषु कवितार्किककेसरी इति बिरुदाङ्किताः श्रीवेदान्तदेशिकनाम्ना प्रथिताः श्रीवेङ्कटनाथाचार्याः सुविख्याताः प्राकृत द्रविड गैर्वाण भाषासु तैर्विरचिताः ग्रन्थाः सुप्रसिद्धाः बहवस्सन्ति तेषु यादवाभ्युदयमिति काव्यं वस्तुतः महाकाव्यं हंससन्देशं पादुकासहस्रमिति स्तोत्रकाव्यम् इत्येते ग्रन्थाः सुप्रसिद्धाः तदतिरिच्यापि भाषायां विविधप्रक्रियासु तैः समृद्धाः शताधिकसंस्कृतग्रन्थाः वेदवेदाङ्गेषु विविधशास्त्रेषु च तेषां परिज्ञानं भाषायां तेषाम् अप्रतिमप्रतिभाञ्च प्रतिपादयन्ति अत एव ते वेदान्ताचार्यः कवितार्किककेसरी सर्वतन्त्रस्वतन्त्रः इति नामभिः समलङ्कृताः तेषां रचनासु सर्वार्थसिद्धिः न्यायपरिशुद्धिः न्यायसिद्धाञ्जनं मीमांसापादुका अधिकरणसारावली शतदूषणी सच्चरित्ररक्षा पाञ्चरात्ररक्षा इत्यादि दार्शनिकग्रन्थाः अन्तर्भवन्ति श्रीवैष्णवसम्प्रदायप्रवर्तकैः श्रीरामानुजाचार्यैः विरचित श्रीभाष्यग्रन्थस्य तत्त्वटीका तात्पर्यचन्द्रिकाख्या एवञ्च श्रीयामुनाचार्यविरचितगीतासङ्ग्रहाख्यस्य ग्रन्थस्य गीतासङ्ग्रहरक्षाभिधा टीका ईशावास्य उपनिषदः भाष्यम् इति बहूनां शास्त्रदार्शनिकग्रन्थानां प्रणयनम् एतैः कृतम् इति अत्र विशेषः पञ्चविंशत्यधिकाः स्तोत्रग्रन्थाः अपि वेदान्तदेशिकानां ग्रन्थेषु प्रथिताः ये जनमानसे चिराय अङ्किताश्च उदाहरणरूपेण हयग्रीवस्तोत्रम् अभीतिस्तवम् अच्युतशतकं दशावतारस्तोत्रं दयाशतकं गरुडदण्डकं श्रीस्तुतिः सुदर्शनाष्टकम् इत्येषा आवलिः सुदीर्घा वर्तते देशिकवर्याणां भाषाशैली नारिकेलपाकैव विशिष्य चित्रकाव्येषु गद्यकाव्येषु च तैरुपयुक्तः शब्दराशिः संक्लिष्टपदबन्धनं सुदीर्घसमासगुम्फितपदविन्यासः विषयोपस्थापनशैली इत्यादीनां परिशीलनेन तेषां सर्वतन्त्रस्वतन्त्र इति नाम सार्थकतामेति इति वक्तुमलम् अग्रेषु केषुचित् भागेषु देशिकवर्यैः विरचित महावीरवैभवम् अथवा रघुवीरगद्यम् इत्याख्यग्रन्थस्य पठनम् अस्माभिः यथाशक्ति क्रियते अधुना कृतेः कर्तुः विषये
किञ्चिदुक्तम्। अग्रे रघुवीर गद्याख्यकृतेः विषये किञ्चिदुच्यते। वाल्मीकिविरचितं श्रीमद्रामायणं लोके सर्वेभ्यो सुपरिचितमस्ति। उच्यते खलु, यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायणी गाथा लोकेषु प्रचरिष्यति इत्युक्तरीत्या रामायणम् अधुनापि कलियुगे प्रसिद्धा वर्तते एषा कथा, रामायणी गाथा। वाल्मीकिविरचितरामायणे षट्काण्डानि सन्ति। देशिकवर्यैः रघुवीरगद्याख्यग्रन्थेऽपि वाल्मीकिरामायणवत् षट्काण्डानि सन्ति, षट्विभागाः सन्ति। रघुवीरगद्यमिति ग्रन्थे सैवकथा अर्थात् सीतारामयोः कमनीया या कथा वर्तते, सैवकथा गद्यकाव्यरूपेण उक्ता वर्तते। तत्र प्रत्येकं काण्डे विशेषघट्टान् परिलक्ष्य स्वविलक्षणया शैल्या देशिकवर्यैः विषयाः उपवर्णिताः। यद्यप्यारम्भस्तरे प्रयुक्तशब्दानाम् अवगमनं कठिनं स्यात्, तथापि धीरोदात्तस्य श्रीरामस्य कथा, काव्यकर्तुः भाषाशैली, कथया सह शास्त्रान्तरविषयाणाम् अवगमनम् इत्येते अंशाः अस्य पाठनाय पठनाय च अस्मान् प्रेरयन्ति। प्रयुक्तः पदविन्यासः न केवलम् अस्य अध्ययनाय अस्मान् प्रचोदयति, एवञ्च तद्गद्यं कण्ठस्थीकर्तुमपि अस्मासु इच्छा जागर्ति। विषयपरिज्ञानलिप्सा तु अस्मान् क्रमेऽस्मिन् उपक्रामयति इत्यत्र नास्ति संशयलेशोऽपि। एवमत्र ग्रन्थकर्तुः विषये, ग्रन्थस्य विषये च किञ्चिदुक्तम्। अग्रिमभागेषु रघुवीरगद्यम् अथवा महावीरवैभवम् इति स्तोत्रकाव्यस्य परिशीलनं करवाम। स्वस्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।